नमस्ते वार्ता संस्कृतं प्रति स्वागतम् इयमत्र आर्या आदौ प्रमुखाः वार्ताः। प्रचण्डवृष्टिः आगच्छति। राज्ये अतितीव्रवृष्ट्याय चेतावनी। 8 जनपदेषु रेड् अलर्ट्, 4 ऑरेंज अलर्ट्। अस्मिन् मासस्य 8 दिनपर्यन्तं वृष्टिः भविष्यति इति केन्द्रवातावरणसंस्था। आपत्तिग्रस्तमेखलेषु कारुण्यस्पर्शः। जलप्रवाहे एकस्मिन् स्थाने कृते सहायहस्तः। कोट्टयम् ऐमने अविश्यवस्तूनि दत्त्वा बीजेपी प्रवर्तकाः। सीमाप्रदेशेषु रैल् गतागतं सुगमं कर्तुं केन्द्रः। वर्षद्वयेन रैल्वे शृङ्खलायाः विस्तारं भविष्यति। 45 कोटिरूप्यकाणां पद्धतिः सज्जः। अर्बुदरुग्णेभ्यः एमर्जेन्सी कोटा चीटिकाशुल्कः च आनुकूल्यानि प्रकल्पयिष्यन्ति। परमाणु निरायुधीकरणं प्रति इरान् आगमिष्यति इति प्रतीक्षायाम् अमेरिकायाः राष्ट्रपति डोनाल्ड ट्रम्पः अन्तिमनयस्य पूर्वम् इरानं धारणायाम् आगन्तुम् अवसराः प्रददाति ट्रम्पः अवदत्। समये अस्मिन् कुवैतस्य अमेरिकीयसैनिककेन्द्रान् प्रति इरान् आक्रमणम् अकरोत्। ओमानस्य तीरे नौपतनस्य उपरि आक्रमणम् अभवत् इति ब्रिटिश् मैरिटैम् ट्रेड् ऑपरेशन्स्। शान्तिधारणां प्रति आगन्तुम् इरानम् अवसराः ददाति इति नये अस्ति डोनाल्ड ट्रम्पः। परमाणु निरायुधीकरणस्य सम्बन्धी धारणायाम् इरान् आगमिष्यति इति प्रतीक्षायाम् अस्ति इत्यपि सः अवदत्। आवश्यकं चेत् शक्तं सैनिकप्रक्रमाय सज्जा इत्यपि डोनाल्ड ट्रम्पः व्यक्तकरोत्। I want to give them every last chance before decapitation. Very tough to do what we have still planned. We'll see what happens. But it's a very, very tough thing to do. To do an attack that big on a country, I'd rather not do it. Now, we've already through lots of large attacks, but they were normal large. Hopefully they'll come to their senses, because what happened cannot have a nuclear weapon, but hopefully they'll come to their senses. So they called me and they said, please don't attack, we'll make a deal. समये अस्मिन् कुवैटस्य अमेरिकीय सैनिककेन्द्रान् प्रति इरान् आक्रमणम् अकरोत्। स्फोटनत्रयं जातमित्यस्ति प्रतिवेदनम्। होर्मुस् तीरे एका नावायाः उपरि आक्रमणम् अभवत् इति ब्रिटिश् मैरिटैम् ट्रेड् ऑपरेशन्स् असूचयत्। होर्मुस् नौपतनस्य उद्घाटनम् इत्यादि विषयं प्रति धारणा अभवत् इति ट्रम्पः पूर्वमुक्तमासीत्। इरानस्य आवश्यानुसारमासीत् आक्रमणस्य स्थगनमिति सः व्यक्तकरोत्। वार्तादलं जनम्। श्रीरामद्वारा भारतम् अवगमनाय प्रचलितमहायज्ञस्य नाममस्ति श्रीरामराज्यं। 26,200 सम्पन्नम्। कोळिकोड सनातनधर्मपाठशालाया संघटित रामायणसङ्गमम् कार्यक्रमे जनसहभागितया सम्पन्नम् अभवत्। रामायणम् इति महनीयग्रन्थस्य प्राधान्यं बालकेषु प्रसारयेत् इत्यस्ति सङ्गमस्य मुख्यलक्ष्यम्। रामायणश्लोकैः भक्तिसान्द्रं निमेषाः। रामं ज्ञात्वा रामराज्यसङ्कल्पं प्रति उत्थानम्। रामायणश्लोकैः भक्तिसान्द्रं जातम् अन्तरीक्षम्। समूहं रामायणपारायणेन तथा भक्तिगानेन आत्मीयभावे उद्धृतः अभवत् सङ्गमः। बालानां युवकानां च मध्ये रामायणस्य धार्मिकमूल्यानि भारतीयसंस्कृतिः च वृद्धिपोषणार्थम् आरम्भं कृतमस्ति एतद् भव्यसङ्गमः। भगवतः श्रीरामस्य धार्मिकबोधः स्वजीवने आगतप्रतिसन्धीन् सः कथम् अतिक्रामति इत्यादि विषयद्वारा भारतीयपैतृकं प्रति इतोपि ज्ञायते बालाः। स्वामी जिदात्मानन्दस्वरति रामायणसङ्गमस्य उद्घाटनमकरोत्। രാമായണം പോലെ ശ്രേഷ്ഠമായ ഒരു കുടുംബ കഥ നമുക്ക് കാണിച്ചു തരാനില്ല. രാമായണത്തിലെ ഓരോ കഥാപാത്രങ്ങളും നമുക്ക് റോൾ മോഡലുകളാണ്. സ്നേഹത്തിന് വേണ്ടി പരസ്പരം മത്സരിക്കുന്ന സഹോദരന്മാരുടെയും സഹോദരിമാരുടെയും ഒക്കെ കഥ പറയുന്ന ഈ രാമായണമൊക്കെയാണ് നിത്യവും രാമായണം നിത്യവും നമ്മുടെ വീടുകളിലൊക്കെ വായിച്ചിരുന്നെങ്കിൽ നമ്മുടെ മക്കളെ നമ്മുടെ ധർമ്മത്തിന് അനുഷ്ഠിതമായി നമ്മുടെ ഗ്രന്ഥങ്ങളൊക്കെ പരിചയപ്പെടുത്തണം. രാമായണവും ഭഗവത്ഗീതയും അതുപോലുള്ള എത്രയോ നമുക്കൊരു ഗ്രന്ഥമല്ലൊരു ഗ്രന്ഥശാല തന്നെയാണുള്ളത്. ഇതൊക്കെ ചെറുപ്പത്തിൽ തന്നെ പരിചയപ്പെടുത്തുന്ന സംവിധാനങ്ങൾ ഉണ്ടാവണം. അതിനുവേണ്ടി അനേകം ആചാര്യന്മാർ അനേക ആശ്രമങ്ങൾ എന്ന കൂട്ടായി പ്രവർത്തിച്ചു വരുന്നുണ്ട്.
बालाः तेषां मातापितरौ च मिलित्वा समूहपारायणम् अकरोत्। रामायणपारायणमतिरिच्य विभिन्नकार्यक्रमाः सांस्कृतिकसङ्गमः च अभवत्। वार्तादलं जनम्। अर्बुदमुक्तेः प्रयत्नं कुर्वन् सहस्रशेभ्यः रुग्णेभ्यः परिवाराय च समाश्वासं विधाति इण्डियन् रेल्वे। चिकित्सायां वर्तमानरुग्णेभ्यः एमर्जेन्सी क्वाटा तथा आनुकूल्यानि प्रदातुं रेल् मन्त्रालयं निश्चिनोत्। चीटिका विलम्बेन हेतुना चिकित्सा विलम्बः रुग्णादिकरणाय पद्धतिम् आविष्करोति इति रेल्वे। अर्बुदबाधितेभ्यः यथासमयं चिकित्साप्राप्तिः अधिजीवनाय अत्यावश्यं भवति। किन्तु प्रधाननगराणां स्वास्थ्यकेन्द्राणि प्रति यात्रानिमित्तं चीटिकाप्रापणं विना सहस्रशः रुग्णाः प्रतिदिनं दुरितमनुभवन्ति। प्रतिसन्धिपरिहाराय केन्द्र रेल् मन्त्रालयम् अर्बुदरुग्णेभ्यः एमर्जेन्सी क्वाटा चीटिकाशुल्के आनुकूल्यानि च प्रकल्पितानि सन्ति। प्रधान रेल् यानेषु 12 आसन्दानि अर्बुदरुग्णेभ्यः परिजनेभ्यः च आरक्षितानि सन्ति। स्लीपर्, थर्ड एसी, सेकेण्ड् एसी, फस्ट् क्लास्, एसी चेयर् कार् विभागेषु परिगण्येदं लप्स्यति। अङ्गीकृतस्वास्थ्यकेन्द्रस्य वैद्यकीयप्राधिकारिणा साक्षीकृत प्रमाणैः EQ कण्ट्रोलिङ्ग् आफीसर् संविधं नो चेत् PRS कौण्टर् वासं प्रार्थनीयम्। चीटिकया साकं शुल्के आनुकूल्यानि च रेल्वे प्रदाति। स्लीपर् क्लास्, थर्ड एसी मध्ये च रुग्णेभ्यः निःशुल्कं यात्रा अनुवदन्ति। अन्यत्र 50तः 75 पर्यन्तं न्यूनता भवति। परिजनेभ्यः 75% शुल्कन्यूनता रेल्वे प्रकल्पयति। आर्थिकसमस्या वर्तमानरुग्णेभ्यः पद्धतिरियं प्रयोजनकरं वर्तते। वार्तादलं जनम्। जम्मूकाश्मीरस्य पूञ्च् रक्षासेनायाः समयोजितं धीरं प्रवर्तनेन महत् दुरन्तात् रक्षा प्राप्तमस्ति। सीमाप्रदेशे बेतर् नद्यां प्रलयजले बाधितान् ग्रामीणजनान् तैः संरक्षितानि मृगानि च अर्धरात्रौ विलम्बेन प्रवर्तनायां दौत्यपरिश्रमेण रक्षाम् अकरोत्। काश्मीरस्थ एकैकपौरस्यापि जीवनस्य रक्षणं कर्तुं सेना सज्जम् इति विषयम् इदं प्रतिपादयति। जम्मूकश्मीरस्थ पूञ्च् जनपदे जनानां सुरक्षा पुनरपि दृढीकृत्य अस्माकं रक्षकाः ह्यः रात्रौ बेतार् नद्यां झटिति प्रवृत्ते जलप्रवाहेन तद्देशस्थजनानां तैः संरक्षित मृगाणि अपि जलप्रवाहे अन्तर्भूताः अभवन्। विषयमिदं ज्ञात्वा झटिति एव जम्मूकश्मीरस्थ आरक्षकाः प्रान्तीयदुरन्तनिवारणसेना तद्देशवासिनः च मिलित्वा दौत्याय सिद्धताम् अकुर्वन्। होरे अन्धकारे महती जलप्रवाहम् अपि प्रतिरोधं कृतम् आसीत्। घण्टानां परिश्रमात् परम् अर्धरात्रौ सर्वानपि पूर्ण आरोग्येन सुरक्षित स्थानं प्रापितवन्तः आसन्। आज ये जो नाले में पानी अचानक से आ गया, माल मवेशी चराने वाले बंदे कुछ पानी की ज़द में आ गए थे, जिसमें एक मर्द था और 3 औरतें थी। तो अभी तक वेट किया, जब पानी कम नहीं होने का नाम ले रहा था, पानी बढ़ रहा था, तो अभी J&K पुलिस चौकी ऑफिसर साहब आ गए, थाने से भी पुलिस आ गई। उनकी मदद से और गाँव वालों की मदद से पूरा माल सेफ बाहर निकल गया। इंसान भी जो थे 3 लेडीज और 1 जेंट्स था, वो भी बाहर आ गए। काश्मीरस्थ पर्वतप्रदेशेषु केन्द्रसर्वकारस्य प्रादेशिकभरणकूटस्य च एकोपनेन कृत दुरन्तनिवारणसंविधानम् आसीत्। अवसरेषु जीवां रक्षां कर्तुं सहायं भवति। भीकरताविरुध्य न केवलं प्रकृतिदुरन्ते अपि जनानां संरक्षकस्थाने वयं भवामः इति पुनरपि सुरक्षासेना स्वीयप्रवर्तनेन उक्तम् आसीत्। वार्तादलं जनम्। वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।